स्फुरद्विद्युदुल्लासवालाग्रखण्ड चणत्कारनादप्रवृद्धाट्टहासं भजे वायुसूनं भजे रामदूतं भजे वज्रदेहं भजे भक्तबिन्दुम् प्रपन्नानुराग प्रभाकाञ्चनाङ्कं जगद्गीतशौर्यं तुषाराद्रिधैर्यं त्रिणीभूतहेतिं रणोद्यभूतिं भजे वायुपुत्रं पवित्रात् पवित्रम् भजे हे मरं भावने नित्य त्यवासं भजे बालभानुप्रभाचारुहासं भजे चन्द्रिकाकुन्तमन्तारहासं भजे सन्तदं जाम सर्वेश भजे लक्ष्मणप्राणरक्षासु सुदक्षम्, भजे तोषितानेकगीर्वाणपक्षम् भजे घोरसङ्ग्रामसीमाहदक्षं भजे राममन्त्रप्रचारे सुदक्षम् मृगाधीशनाथं क्षिदिक्षिप्तपादम् घनाक्रान्तजङ्कडिस्तोडुशङ्खम् अजाण्डस्तकेशं भुजश्लेषिताशं जयश्रीसमेतं भजे रामदूतम् चलद्वालखातं भ्रमचक्रवालं कठोराट्टः महासिंहनादात् विशीर्णत्रिलोकं त्रिलोकं भजे चाञ्जनेयं प्रभुं वज्रकायम् रणे भीषणे मेखनादे सनादे सरोषं समारोप्य सौमित्रिमंसे खनानां खगानं सुराणां च मार्गे नडन्तं ज्वलन्तं हनुमन्तमीठे नखत्वस्तजम्भारिदम्भोलितारम् भुजाग्रेण निर्भूतकालाग्रदण्डं पदाखादभीता हि जाताधिवासं रणक्षोणिदक्षं भजे पिङ्गलाक्षम् महाभूतपीठां महोत्पादपीठां महाव्याधिपीठां महाधिप्रपीठां हरत्याशुते पादपद्मानुरक्ती नमस्ते कविश्रेष्ठ रामप्रियाय समुद्रं तरङ्गादिरौद्रं विनिद्रोऽविलङ्क्यो दुसङ्घं स्तुतो मर्त्यसङ्घै निरादङ्गमाविश्यलङ्काम्बिशङ्गो भवानेव सीताभियोगापहारी क्षमानाथनाम्ना क्षमाजेशनाम्नाह्यशोकाम् सशोकां विहाय प्रकर्षात् वनं तत्खनं जीवनं दानवानं पिवाट्यप्रहृष्यन् हनुमस्त्वमेव जने हारयन् भीतिपीठां शरीरे निरूढं ऋणारूढगाढप्रताप ത്പാദക്തിവത്ഭക്തിരക്തി കുരും ഹനൂമത് പ്രഭോ മേ ദയാലോ नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महाकालकालाय तुभ्यं नमस्ते महामर्त्यकायाय तुभ्यं नमस्ते सदा स्वामिकार्याय तुभ्यं नमस्ते सदा स्वामिकार्याय तुभ्यम्